त्वन्नः त्वम्हिमन्यो विभूत्योया स्वयम्भूद्भावोऽभिमातिशाः विश्वदर्शनिश्वरिस्सः भागस्तन्नवपरेतोऽस्मिदभकृत्वा प्रदेतः अयन्ते अस्युपमे ख्यर्वान् प्रतीतेन सहुरे विश्वधायः मन्यो वज्रन्नभिमामाववृत्स्वहना वदस्यो नदवोऽध्यापे अभिप्रेहि दक्षिणतो भवामेधा वृत्राणि जङ्घना बभूरि जुहामिते धरुणम् मध्वो अग्रमुभावुपांशु प्रथमाभिभावा त्वया मन्यो सरधमारुजन्तो अर्षमाणा सदृशिता मरुत्वः तिग्मेशवायुधारं दिशानाभिप्रयौ धुनरो अग्निरूपाः अग्निरिव मन्यात्विषितः सहस्वधेनानीर्नः सहुरे हूतयेधि हत्वा यशत्रून् विभजस्व वेदो निमानो विमृधो नदस्व सहस्वमन्यो अभिमातिमस्मे रुजन् रुणन् प्रमुरणन् प्रेशत्रूनो युग्रन्थे पाजो नन्वारुरुद्रे वशीवसन्नयसजेकजत्वम् एको बहूनामसि मन्यवेलितो विषं युतये संसिजादि अकृत्तरुक्त्वया ध्रुवन्ते राजा वरुणो ध्रुवन् देवो बृहस्पतिः ध्रुवन्त इन्द्रश्चाग्निश्च राष्ट्रं धारयतां ध्रुवं ध्रुवेण हविषा तस्मै देवादिब्रवन्न अयं च ब्रह्मणस्पतिः पर्वतजिवा विचाचलिः इन्द्रजिवेह ध्रुवस्तिष्ठा इह राष्ट्रमुधारय अभितिष्ठपृतन्यतः अधरे सन्तु शत्रवः इन्द्रजिवौ वृत्रः तिष्ठा अपः क्षेत्राणि सञ्जयन् इन्द्रयेण मदे धरतु देवेजुषता कांसोऽस्मितां हिरण्यप्राकाराणां ज्वलन्तीं धृप्तां तर्पयन्तीं पत्नीं